ଆଜ୍ଞା, ଜୟ ଜଗନ୍ନାଥ। ହରି ବୋଲ, ହରି ହରି ବୋଲ, ହରି ହରି ବୋଲ। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। समेधाग्निन्दो वस्यता घृतैर्वोधायता तेथेम् आस्मिन्नाहव्याजुहोतना सुसामिद्धाय शोचिषे घृतं ते ब्रह्मोहोतना अग्नये जातवेदसे तं त्वा समिद्भिरङ्गिरो घृतेन वर्धयामसे बृहच्चोचाय विष्ठ्या ओपत्वाग्ने हविष्माते घृताचेर्यन्तु हर्यता ससुवा समेधो मम भोर्भुवस्वरदौरीव भुवोम्ना भुवेरेव वरिमणा तस्यास्ते पृथिवी देवयजने पृष्ठे अग्निमन् नादमन्नादायादाधे आयङ्गो प्रशनेरक्रामे दसादन मातरं पुरः पितरं च प्रयंश्चाः अन्तश्चं च प्रयंश्चाः अन्तश्चारते रोचनास्य प्राणादपानते दक्षिणमाहिसो दिवं मा ॐ मा हरिः ॐ मा प्राणादपानते दक्षिणमाहिसो दिवं मा ॐ।